व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशविप्लावयन्माम् आविर्भूयाद्दनकमहिमा मानसे वागधीशा। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। पूर्वदिने एकश्रुतिदूरात् सम्बुद्धो इति सूत्रस्य व्याख्यानं जातमासीत्। तत्र कैयटः एतस्मिन् विषये व्याख्यातवान् यत् तत्र सोन्येन इति सोन्येन सोन्येन विशिष्टः एकश्रुति सप्तमा। यतोहि तत्र तन्त्रेत्तरणे सप्तस्वराः भवन्ति। उदात्तः उदात्ततरः अनुदात्तः अनुदात्ततरः स्वरितः अथ च स्वरिते ये उदात्तः सः अन्येन विशिष्ट एकश्रुति सप्तमः। ये सप्तस्वराः प्रकीर्तिताः। अत्र कैयटः कथयति अनुदात्तेन उपरक्तः सः स्वरः भवति। अनुरक्तत्वं कथं जायते? तत्र शुक्लापटः यथा वर्णान्तरेण युक्तः युक्तेन वर्णान्तरेण युक्तेन द्रव्येण रक्तेन पीतेन हरितेन वा तादृशी तत्र रक्तिमा पीतिमा हरितमा वा दृश्यते श्वेतवस्त्रे तस्य प्रभावात् किञ्चित्। एवमेव कस्यचित् स्वरितस्य उदात्तभागः न अनुदात्तेन अनुरजते इति पृथक् स्वरितः निर्दिष्टः इत्यपि वर्तते। स्वरितस्य अनेके भेदाः सन्ति। के च ते सन्ति एतस्य विषये तेषां परिचयः किञ्चित् दीयते प्रदीपकारेण। जात्यस्वरादयः अष्टौ इति भाष्यकारेण अप्रकृतत्वात् इह नोक्तः। तत्र जात्यः अभिनिहितः क्षैप्रः प्रश्लिष्टः तैरो व्यञ्जनः तैरो विरामकः पादवृत्तः तथा भाव्यः। एवं रूपेण एते अष्टस्वरिताः प्रातिशाख्यग्रन्थेषु अथ च शिक्षाग्रन्थेषु प्रतिपादिताः सन्ति। किन्तु एतेषां विचारः भगवता भाष्यकारेण अत्र न कृतः वर्तते। अत्र एकश्रुतिदूरात् सम्बुद्धो इति सूत्रे तेषां जात्यादीनां विवेचनम् उचितम् आसीत्। तथापि तेषां विवेचनं भगवता भाष्यकारेण कथं न कृतम् इति विषये कैयटः वक्ति अप्रकृतत्वात्। वस्तुतः तेषां यत् विचारः भवति सः विचारः केवलं वेदे एव प्रसिद्धः वर्तते। अन्यत्र तस्य तथा व्यवहारः नास्ति इति कृत्वा एतस्मिन् उदाहरणे तेषां विवेचनं न कृतम्। अथवा तेषां विवेचनं
तत्र पूर्वमेव शिक्षाकारैः अथ च प्रातिशाख्यकारैः विहितमेव विद्यते इति कृत्वा पुनः तत्र पिष्टपेषणमिति मत्वा भगवता भाष्यकारेण तस्य विचारः न कृतः। एवं रूपेण समाहितः। तत्र प्रायः जिज्ञासा भवति समेषां ते जात्यादयः स्वराः के सन्ति, कथं तेषां ज्ञानं स्यात् इति विषये किञ्चित् अयं जनः वदति। तत्र याज्ञवल्क्यशिक्षायां यजुष्प्रातिशाख्ये च स्वरितस्य एते 8 भेदाः कथिताः सन्ति। यथा पूर्वमेव अस्माभिः उक्तं, जात्यः, प्रश्लिष्टः, क्षैप्रः, अभिनिहितः, तैरो व्यञ्जनं, तैरो विरामः, पादवृत्तं तथा ताथा भाव्यः। एवं रूपेण तत्र स्वरित 8 स्वरान् प्रवक्ष्यामि, तेषामेव तु लक्षणं जात्योभिनिहितः, क्षैप्रः, प्रश्लिष्टश्च तथा परः, तैरो व्यञ्जनसंज्ञश्च तथा तैरो विरामकः, पादवृत्तो भवेत् तद्वत् तथा भाव्य इति स्वराः। एवं रूपेण उक्तम्। तत्र प्रथमः स्वरितस्वरः भवति जात्यस्वरितः। तस्य लक्षणम् उक्तं वर्तते, एकपदे नीचपूर्वः सयवो जात्य इष्यते, अपूर्वोऽपि परस्तद्वत् धान्यं सुक्त्वा स्वरित्यदि रित्यपि। किं तात्पर्यम् एतस्य? एक पदे नाम समान पदे, समान पदे अनुदात्तात् परः या पूर्वः अथवा व पूर्वः स्वरितः स्वरः या भवति, तत्र अपूर्वः अर्थात यस्मात् पूर्वं तत्र अनुदात्तः नास्ति, सोऽपि स्वरितस्वरः तत्र जात्यः कथ्यते। यथा मनुष्यानिति सुक्त्वा चं वि इति धान्यमसि स्वः वीर्जम्। अत्र किमस्ति? अत्र पश्यतु तावत् मनुष्यानिति, अत्र मनुष्यानिति अत्र यः अत्र श्याघटकः आकारः सः य पूर्वः वर्तते। य पूर्वः वर्तते अस्माद्धेतोः अत्र अनुदात्तात् पूर्वः अत्र यकारः वर्तते, तत्र सः स्वरितः भवति। स्वरितस्य तस्य सत्वात् अत्र सः स्वरः स्वरितः स्वरः जात्यः इति कथ्यते। एवं सुक्त्वा इत्यत्र अत्र वा घटकः आकारः व पूर्वः वर्तते, अतः सोऽपि तत्र जात्यः स्वरः। एवं चंवि इति, तो चंवि इत्यत्र ईकारः वकार पूर्वः वर्तते। एवं धान्यमसि इत्यत्रापि यकारः या घटकः आकारः य पूर्वः वर्तते। एवं वीर्जम् इत्यत्र या घटकः अकारः य पूर्वः वर्तते। अत्र सर्वत्र जात्य स्वरित स्वरः भवति। तत्र वेदे जात्य स्वरस्य कृते तत्र यथा आंग्लभाषायां यल, तत्र यल इति स्वरूपं भवति। यल इति स्वरूपं तत्र यकारस्य नीचैः वकारस्य नीचैः तत्र दीयते स्वर संचालन प्रक्रियायां। तस्य एवं रूपेण तत्र यथा वीर्जम्, तो वीर्जम् एवं रूपेण सुप्वा मनुष्यानिति एवं चं वि इति धान्यमसि एवं रूपेण तत्र जात्यस्वरस्य स्वरसञ्चालनमपि भवति। अनन्तरं तत्र जात्यस्वरस्य अनन्तरं प्रश्लिष्टस्वरस्य स्वरितस्वरस्य तत्र विचारः भवति। इकारो यत्र दृश्येत इकारेणैव संयुतः उदात्तश्चानुदात्तेन प्रश्लिष्टो भवति स्वरः। किं तात्पर्यमस्ति?
यत्र दीर्घसन्धि भवति तत्र दीर्घसन्धौ तत्र ह्रस्व इकारः प्रथमं वर्तते, अनन्तरमपि ह्रस्व इकारः भवति। तो तत्र प्रथमः इकारः उदात्तः तथा द्वितीयः इकारः अनुदात्तः भवति। सः स्वरितस्वरः तत्र प्रश्लिष्टः भवति। यतो हि यत्र उदात्तात् परः यः अनुदात्तः स उदात्तात् अनुदात्तः स्वरितः इति सूत्रेण स्वरितः भवति। तदा सः स्वरः तत्र प्रश्लिष्टः स्वरः कथ्यते। यथा अभिन्धन्ताम् इत्यत्र अभिइन्धन्ताम्, अत्र एतस्वरस्य विचारः प्रायः पदपाठे आधिक्येन भवति। तो अभि इंधताम, अभि इमं, शुचि इव इति स्थलत्रयम् उदाहरणाय दत्तमत्र वर्तते। अभि इत्यत्र भी घटकः इकारः तत्र पूर्वं वर्तते, इंधताम इत्यत्र द्वितीयः इकारः पश्चात् वर्तते। अभि इमम् इत्यत्र भी घटकः इकारः पूर्वं वर्तते, इमं घटकः इति इकारः पश्चात् वर्तते। एवं श्रुचि इव इत्यत्रापि तथैव, तत्र ची घटकः इकारः पूर्वं वर्तते, इव घटकः इकारः पश्चात् वर्तते। अत्र अभिघटकः इकारः सर्वत्र, सृजि घटकः इकारश्च तत्र उदात्तः भवति। इन्द इम इव घटकः यः इकारः सः अनुदात्तः वर्तते। एवं तत्र स्वरितः भवति, उदात्तानुदात्तस्वरितः। अतः शुक्ल यजुर्प्राते शाख्ये कथितमस्ति इवर्णम उभयतो ह्रस्वम उदात्त पूर्वम अनुदात्त परम स्वरितम, अर्थात पूर्व उदात्तम भवति पश्चात् अनुदात्तम तर्हि स्वरितम भवति इति सूत्रं वर्तते। अत्र विग्रहेषु अर्थात अभि इंधताम, अभि इमं, श्रुचि इव इत्यादिषु स्थलेषु तत्र यदा दीर्घसन्धि क्रियते तदा अभिन्धन्ताम्, अभीमं, सीः, श्रुचिव एतेषु स्थलेषु तत्र प्रश्लिष्ट स्वरः भवति। अत्र कुत्रापि तत्र तस्य प्रश्लिष्टस्य चिह्न विशेषः भवति, क्वचित् तत्र भिन्नः भिन्नः स्वरः भवति। क्वचित् एवं रूपेण तत्र स्वरप्रक्रिया, क्वचित् एवं रूपेण प्रक्रिया भवति। किन्तु एतस्य विषये तत्र विशिष्टः स्वरः कश्चन तत्र सञ्चालनविषये निर्धारितः नास्ति, किन्तु जात्यस्वरविषये यथा पूर्वस्माभिः वर्तते। क्षैप्रस्वरितस्वरः इ उ वर्णौ यदा यदोदात्ता वा पद्येते यवौ क्वचित् अनुदात्ते परे नित्यं विद्या क्षैप्रस्य लक्षणम्। अत्र क्षैप्रस्वरस्य विचारः। यस्मिन् अवसरे उदात्तः इकारः अथवा उकारः भवति तत्र यणि सति पश्चात् क्रमशः यकारः वकारः यः सम्प्राप्यते तस्मिन् स्थले तत्र यकारस्य अनन्तरं यः असवर्णः अनुदात्तस्वरः सः अनुदात्तस्वरः स्वरितः भवति। उदात्तस्वरितोरेण स्वरितोनुदात्तस्य इति सूत्रेण तस्य क्षैप्र इति संज्ञा भवति। यथा त्रिअम्बकम् इति त्र्यम्बकम्, अत्रापि पदपाठविषये त्रिअम्बकम् इति त्र्यम्बकं जजामहे इति सूत्रविषये, तत्र मन्त्रविषये त्रिअम्बकम् इति त्र्यम्बकम्, अत्रापि त्रि इति इकारः तत्र असवर्णः, अत्र अच वर्तते, अम्बक घटकः अकारः, तत्र त्रिघटकः इकारः उदात्तः भवति। अम्बकं घटके अम्बकम् इत्यत्र अकारः अनुदात्तः भवति। यदा यण् जायते तदा उदात्तस्वरितो स्वरितोनुदात्तस्य इति सूत्रेण सह अनुदात्तः अकारः स्वरितः भवति, त्र्यम्बकं यथा। एवं ध्रुवन्नः इति शब्दः, तत्र द्रु अन्नः द्रु इति ध्रुवन्नः, अत्र द्रु घटकः उकारः अत्र वर्तते, अन्न इत्यत्र असवर्णः अकारः वर्तते। परतः अत्रापि यणि सति तत्र द्रु
इत्यस्य स्थाने यः वकारः यण संजातः एतस्य अनन्तरम् अन्यः इत्यत्र यः अकारः सः अनुदात्तः वर्तते, किन्तु यण् सति सः अनुदात्तस्वरः स्वरितः भवति। एवं वाजी अर्वन्, वाजी अर्वन् इत्यत्र जी घटकः इकारः ईकारः तत्र उदात्तः भवति, अर्वन् इत्यत्र अकारः अनुदात्तः वर्तते, किन्तु यदा तत्र यण् सन्धिः जायते तर्हि अत्रापि तत्र यणि सति यः तत्र अनुदात्तः अकारः सः स्वरितः भवति, उदात्त स्वरितो स्वरितोनुदात्तस्य इति सूत्रेण। एवं अभिनिहितस्वर, अभिनिहितस्वरस्य विषये तत्र सामान्येन यत्र पूर्वरूपसन्धिः भवति तत्र अभिनिहितस्वरः, अत्र लक्षणम् एतस्य वर्तते एओ आभ्याम् उदात्ताभ्याम् मकारो विहितश्च यः स यत्र प्रलुप्येत तं चाभिनिहितं विदुः। अर्थात यस्मिन् स्थले उदात्तः एओ भवतः अनन्तरं यः स्वरः अनुदात्तः ह्रस्वः अकारः भवति, सन्धौ सति तस्य लोपः भवति, तदा एवं भूता यः एकारः ओकारो वा स अभिनिहितः स्वरः कथ्यते। अत्र पूर्व यथा पूर्वसमाधिक्तम् अत्र पूर्वरूपसन्धि, पूर्वरूपसन्धि पूर्वपरयोः स्थाने भवति, तर्हि तथा एकारस्य अकारस्य ओकारस्य अकारस्य स्थाने तस्य सन्धेः सत्त्वात् तत्र अकारः न दृश्यते, तस्य यद्यपि तत्र से लोपः न भवति, अत्र अकारः लुप्तः अत्र लिखितं वर्तते ये स यत्र प्रलुप्येत, प्रलुप्येन तत्र आदर्शनं तस्य भवेत्, तस्य केनचित् सूत्रेण लोपः न भवति, अपि सन्धौ सति तत्र तस्मिन् स्थानेपि यतो हि सन्धिर्भवति इति कृत्वा तस्य अभावः जायते। अस्मात् हेतोः अत्र लुप्त इत्यस्य अदर्शनम् इत्येव अर्थः ग्राह्यः। यदा अत्र तेवन्तु इति शब्दः वेदस्य वर्तते, तत्र यदा पदपाठः क्रियते ते अवन्तु इति तेवन्तु, तत्र ते अवन्तु इति विषये अत्र ते घटकः एकारः उदात्तः वर्तते, अवन्ति तत्र अघटकः अकारः अनुदात्तः वर्तते। अनयोः यदा तत्र एकादेशः भवति, अत्र स्वरिते वानुदात्ते पदादौ इति सूत्रेण तत्रापि स्वरितः भवति ते घटकः एकारः, तस्य तत्र अभिनिहितः भवति। एवमेव वेदः असि वेदोसि, अत्र वेदः असि इति तत्र पदपाठः तत्र सन्धौ सति वेदेषु इति भवति, तत्र वेदसा असि इत्यत्र सकारस्य ऋत्वे उत्ते गुणे च कृते वेदो असि इति भवति। एङ्गः पदान्तात् इति सूत्रेण पूर्वरूपे सति वेदोसि इति भवति। अत्रापि अकारस्य लोपः भवति, अत्र ओकारः वर्तते, सः ओकारः अत्र स्वरितः वर्तते, तस्य स्वरितस्य तत्र यः स्वरितः स्वरः तस्य वर्तते तस्य नाम अभिनिहित स्वरितस्वर इति भवति। एवं मरुतः असि मारुतः असि मारुतोऽसि, भागः असि भागोऽसि इत्यत्रापि तथैव भवति। एवमेव तैरो व्यञ्जनस्वर विषये उक्तं वर्तते, उदात्तपूर्वः स्वरितो व्यञ्जनेन युतो यदि एषः सर्वो बहुस्वारस्तैरो व्यञ्जन उच्यते। अर्थात यस्मिन् स्थले उदात्तपूर्वः स्वरितः व्यञ्जनेन युक्तः भवति, एवं भूतः सः स्वरः तत्र तैरो व्यञ्जन कथ्यते। यथा इडे रन्ते हव्ये काम्ये चन्द्रे अदिति, अत्र संपूर्णं पदं तत्र गृह्यते, अतः एषः सर्वो बहुस्वारः तैरो व्यञ्जन इति तत्र उक्तमस्ति। अत्र यथा ईडे रन्ते, अत्र ईडे इत्यत्र ई घटकः इकारः उदात्तः भवति, डे घटकः एकारः अनुदात्तः भवति।
उदात्त अनुदात्त स्वरितः इति सूत्रेण डे घटकः एकारः स्वरितः भवति। एवमेव रन्त इत्यत्र र घटकः अकारः उदात्तः, ते घटकः एकारः अनुदात्तः, किन्तु उदात्ताद् अनुदात्त स्वरिते स्वरितः भवति। एवं हव्ये काम्ये चन्द्रे अदिति सर्वेषु एव तथैव वर्तते। अदिति इत्यत्रापि अ घटकः अकारः उदात्तः, दि घटकः इकारः अनुदात्तः, ति घटकः इकारः अनुदात्तः, उदात्ताद् अनुदात्त स्वरितः इति सूत्रेण दि घटकस्य इकारस्य तत्र स्वरितस्वरः भवति इति कृत्वा अयं स्वरितस्वरः तैरो व्यञ्जनसंज्ञकः वर्तते। इत्थम् एषु स्थलेषु उदात्तात्परः एवमपि अत्र सः स्वरः यथा इडे इत्यत्र, रन्ते इत्यत्र, हव्ये इत्यत्र, काम्ये चन्द्रे अदिति अत्र एते सर्वेपि व्यञ्जनपूर्वाः वर्तन्ते। व्यञ्जनं पूर्वं यस्मात् इति व्यञ्जनपूर्वः। तो एवं भूतः स्वरः स्वरितस्वरः तैरो व्यञ्जन कथ्यते। एवमेव तैरो विरामः अवग्रहात् परो यस्तु स्वरितः स्यादनन्तरः तैरो विरामं तं विद्यादुदात्तो यद्यवग्रहः। अत्रापि पदपाठ समये यदा समासादि स्थले यह तत्र विग्रह प्रदर्शनं क्रियते तत्र अवग्रह यह भवति सः उदात्तः भवति। अर्थात् तस्मात् अवग्रहात् उदात्तात् परः यः स्वरितः स्वरः सः तैरो विराम स्वरितः कथ्यते। कथं? यथा गोपति इति शब्दः वर्तते, गवां पतिः गोपतिः। अत्र गोपतौ इत्यस्य यदा पदपाठः भवति तदा गोपताविति गोपतौ एवं रूपेण भवति। तो अत्र गोपतौ इत्यत्र मध्ये तत्र अल्पविरामः यः गृह्यते स एव अवग्रहः। तत्र अवग्रहे अत्र गोपतौ इत्यत्र गोघटकः ओकारः तत्र उदात्तः भवति, तस्मात् परः प घटकः आकारः स्वरितः भवति। एवमेव पतौ इत्यत्र पा घटकः आकारः यः स्वरितः सः स्वरितः स्वरः तैरो विराम इति कथ्यते। एवं तैरो विराम स्वरित स्वरः न केवलम् अत्र तिगन्ते भवति, स च कृदन्तेऽपि भवति, स्तद्धितेऽपि भवति, समासेऽपि भवति, एकशेषेऽपि भवति। यथा कृत विषये समद्ध इति सम इद्धः, तो समिद्ध इति अत्र समिद्ध इति शब्दः वर्तते। समिद्ध इति सम इद्धः। अत्र यः पदपाठः अत्र क्रियते तो तस्मिन् पदपाठे अत्र यः अवग्रहः कृतः वर्तते, अवग्रहः कः वर्तते? अत्र अवग्रहः वर्तते समिद्ध इति। तो समिद्ध इति मध्ये कश्चन विरामः, तत्र ध घटकः अकारः तत्र समद्ध इत्यत्र, तो इत समिद्ध इत्यत्र इद्ध घटकः यः इकारः सः अनुदात्तः, सम घटकः समित्यत्र स घटकः यः आकारः सः उदात्तः। अतः उदात्ताद् अनुदात्त स्वरित इति सूत्रेण इद्ध घटकः इकारः स्वरितः भवति, तस्य तैरो विराम इति संज्ञा भवति। एवं तद्धित विषये यथा गौ अस्ति अस्य असौ गोमान्, अत्र प्रयोगः भवति गोमदिति, तो गोमदिति गोमत् इति, अत्र गोमत् इति मध्ये विरामः अल्पविरामः, अतः अत्र गो घटकः ओकारः उदात्तः, तस्मात् परः म घटकः अकारः स्वरितः भवति। यतोहि मतु प्रत्ययः पित् वर्तते, अनुदात्तौ सुप्पितौ इति सूत्रेण सम्पूर्ण मतु प्रत्ययः तत्र अनुदात्त वर्तते कृत्वा उदात्ताद् अनुदात्तस्य इति सूत्रेण म घटकः आकारः स्वरितः भवति। अयं स्वरितस्वरः तत्र तैरो विराम संज्ञकः भवति। एवं समासेऽपि यथा गोपत इत्यस्य उदाहरणं पूर्वं दत्तमेव, एक शेष इति ता तयति ता ताम्, अत्र ताः इति, सा च इति ताः, अत्र एक शेषः। तो ता
ता इति। अत्र ता घटकः आकारः उदात्तः, द्वितीयः ता घटकः आकारः अनुदात्तः। फलतः अत्रापि तत्र द्वितीयः ता घटकः आकारः अनुदात्तः भवति, उदात्तादुदात्तस्य स्वरितः भवति। एवमेव पादवृत्तस्वरविषये विवेचनं वर्तते। स्वरे च स्वरिते चैव विवृतिर्यत्र दृश्यते पादवृत्तो भवेत् स्वारः श्वेत्र आदित्य दर्शनम्। अर्थात यस्मिन् स्थले स्वरितः स्वरः परः भवेत् अनन्तरं तत्र मध्ये तत्र स्वरद्वयोः स्वरयोः मध्ये तत्र यः सन्धि तस्य सन्धेः अभावः तत्र दृश्येत। एवं पूर्वस्वरः उदात्तः भवेत्, सः स्वरितः स्वरः पादवृत्तस्वरः कथ्यते। यथा अत्र उच्यते श्वेत्र आदित्यानां का इं पुत्र ईदे अथर्पणः। अत्र किमस्ति? यदा श्वेत्र आदित्य इति लिखितं वर्तते। अत्र श्वित्र त्र घटकः आकारः तत्र उदात्तः वर्तते। आदित्यानां तत्र आ घटकः आकारः तत्र अनुदात्तः वर्तते। उदात्तादनुदात्तस्य तत्र स्वरितः भवति। अत्र द्वयोः स्वरयोः मध्ये अर्थात् त्र घटकस्य अत्र घटकः आकारः पूर्वः वर्तते, आदित्यत्र आ घटकारः आकारः अनुदात्तः पश्चात् वर्तते। मध्ये कश्चन सन्धिर्नास्ति। कथं सन्धिर्नास्ति? अत्र प्रकृतिभावस्य स्वरूपं वर्तते। अतः अत्र आ घटकः आकारः यः स्वरितः वर्तते तस्य पादवृत्तस्वरितः इति संज्ञा जायते। एवं का ईम इत्यत्रापि का ईम इत्यत्र का घटकः आकारः उदात्तः, ईम घटकः ईकारः अनुदात्तः। उभयोः मध्ये अत्र सन्ध्याभावः वर्तते। फलतः अत्र ईम घटकः यः ईकारः यः अनुदात्तः वर्तते सः स्वरितः भवति, तस्य पादवृत्ति इति संज्ञा वर्तते। तं पुत्रो ईधे अथर्वणः। अत्र पुत्रशब्दः पिशोन्तोदात्तः इति सूत्रेण अन्तोदात्तः वर्तते। ईधे इत्यत्र ईकारः उदात्तः भवति, अत्र अनुदात्तः भवति। अत्रापि पूर्वरूपस्य स्वरूपं वर्तते, प्रकृतिभावस्वरूपं नहीं, पूर्वरूपे प्रकृतिभावस्वरूपं वर्तते। फलतः अत्रापि ईधे घटकः यः ईकारः सः स्वरितः भवति। एवं रूपेण पादवृत्तस्य विचारः जायते। तथैव ताथाभाव्य स्वरितस्वरस्य विचारः भवति। उदात्ताक्षरयोर्मध्ये भवेन्नीचस्त्वग्रः तथा भाव्यो भवेत् स्वारः तनूनप्त्रे निदर्शनम्। अर्थात यत्र द्वयोः उदात्तयोः मध्ये कश्चन एकः वर्णः अनुदात्तः भवेत्, सः अनुदात्तस्वरः तत्र उदात्तानुदात्तस्वरितः सूत्रेण स्वरितः भवति। फलतः अयं स्वरितस्वरः तथा भाव्यः कथ्यते। यथा तनूनप्त्रे। अत्र तनूनप्ते इत्यत्र अत्र त घटकः आकारः एवं नप् तत्र नु नप्ते इत्यत्र नप्त्रे घटकः यः नकारः उभौ तत्र उदात्तौ वर्तेते। मध्ये या नु घटकः उकारः वर्तते स च अनुदात्तः वर्तते। तस्य उदात्तादनुदात्तस्वरितः सूत्रेण स्वरितः भवति। सः स्वरितः स्वरः तत्र तथा भाव्यः स्वरितः स्वरः कथ्यते। एवं रूपेण एतेषां जात्यादीनां विवेचनं वर्तते। इत्थं तत्र विचारः अयं विचारसङ्केतः प्रदीपकारेण तत्र कृतः वर्तते। एवमेव तत्र यद्यपि टिप्पण्यां महाभाष्यस्य अयं विचारः
तत्र दाधिमथेन कृतः वर्तते, किन्तु तत्र केवलं श्लोकः केवलं वर्तते, तेषां तथा व्याख्यानं नास्ति। किन्तु एतद् व्याख्यानं प्रातिशाख्यग्रन्थेषु अथ च शिक्षाग्रन्थेषु सम्यक्तया कृतं वर्तते। द्वितीयं सूत्रम् अत्र वर्तते, न सुब्रह्मण्यां स्वरितस्य तूदात्तः। अत्र सुब्रह्मण्यायां स्वरितस्य तूदात्तः, एतस्य किं तात्पर्यं वर्तते? एतस्य अर्थः भवति, अत्र यत्र यः गद्यात्मकः मन्त्रः वर्तते, तत्र गद्यात्मकमन्त्रे अत्र सुब्रह्मण्य तस्य नाम सुब्रह्मण्यानां निगदः, तस्य गद्यात्मकस्य मन्त्रस्य यः स्वरूपं तत् सुब्रह्मण्य इति भवति। अतएव अत्र लिखितं सुब्रह्मण्यानां निगदः। निगदा इत्यस्य किं तात्पर्यम्? अत्र यजुरात्मकं यन्मन्त्रवाक्यं वर्तते स निगदः। एतस्मिन् विषये तत्र कथयति, प्रतिपादयति हरदत्तः। कथयति सः, अपादबन्धे गतिर्वर्तते यथा गद्यमिति निःशब्दः प्रकर्षे उच्चैः अपादबन्धं यजुरात्मकं यन्मन्त्रं मन्त्रवाक्यं पठ्यते स निगदः। नितरां गद्यते इति निगदः। सः तत्र मन्त्रः सुब्रह्मण्य शब्दोपलक्षितत्वात्, सुब्रह्मण्य शब्दः परित्यक्त स्त्रीलिंगे एव नाम। तो सुब्रह्मण्य शब्दः यत्र परित्यक्त स्त्रीलिंगः, यत्र स्त्रीलिंगः स न भवेत् एवं रूपेण कश्चन, तथा भवति ओंकारः। अदेव ओंकारः शब्दः तत्र गृह्यते। यज्ञकर्मणि विभाषा छन्दसि इति च एकश्रुतिः प्राप्तः अत्र प्रतिषेध्यते। अर्थात् यज्ञकर्मण्य जपनिंखसामस् विभाषा छन्दसि इति सूत्राभ्याम् अत्र एक श्रुतिः या प्राप्ता भवति। तो सुब्रह्मण्यां निगदे तत्र सा एक श्रुतिः प्रतिषेध्यते। अतः सुब्रह्मण्य सूत्र न भवति, किन्तु सूत्रेण विहितः यः स्वरितः, तस्य स्वरितस्य उदात्तः भवति। तात्पर्यं किम्? यत्र एक श्रुतिः प्राप्ता भवति, सा एक श्रुतिः यत्र निषिध्यते अनेन सूत्रेण, किन्तु यः एवं भूतः स्वरः उदात्तानुदात्तस्य स्वरितः जातः सः उदात्तः भवति इति एतस्य तात्पर्यं वर्तते। अतएव काशिकाकारेण अत्र सुब्रह्मण्योम इन्द्रागच्छ हरिव आगच्छ मेधातिथेर्मेषवृषणस्वस्य मेने एवं रूपेण मन्त्रः तत्र पठितः वर्तते। तो सुब्रह्मण्योमित्य सुब्रह्मण्य ओम इति, एवं इन्द्र आगच्छेत। एवं अत्र सन्देह विषयः भवति। अत्र सुब्रह्मण्य ओम इत्यत्र सुब्रह्मण्य घटकः यः आकारः सः उदात्तः भवति। ओम इति घटकः यः ओकारः सोऽपि उदात्तः भवति। अत्र सुब्रह्मण्य शब्दः अपरित्यक्तः भवति। अत्र ओकारस्वरितः ओकारः अत्र स्वरितः भवति। अतः तित् वर्तते। ओंकारः तित्स्वरेण स्वरितः। अत्र सुब्रह्मण्य शब्दः सुब्रह्मणि साधु इति सुब्रह्मण्य, अर्थात यत् तत्र साधु इति यत् प्रत्यय, यत् प्रत्ययस्य सत्त्वात् सुब्रह्मण्य शब्दोऽपि स्वरितः भवति। तित्स्वरेण सः स्वरितः भवति। तत्र यः टाप् प्रत्ययः इत्यपि टाप् प्रत्ययः पित्वात् अनुदात्तः भवति सुपितैः सूत्रेण। किन्तु यदा अत्र एकादेशः दीर्घरूपः एकादेशः भवति, उदात्त स्वरितयोः स्थाने स्वरितः एव एकादेशः जायते।
स्वरिते वानुदात्ते पदादौ अतः आन्तर्यात् स्वरितः सर्वति निपातेन ओम शब्देन अत्र ओमांगोश इति सूत्रेण अत्र पूर्व तत्र पररूप संधि भवति सापि यः एकादेशः उदात्त स्वरितो स्थानिकः अत्र एकादेशः सोऽपि स्वरिते वानुदात्ते पदादि सूत्रेण स्वरितः भवति। एवं एतस्य स्वरस्य विधानम्। एवं इन्द्र आगच्छेत्यत्रापि इन्द्र शब्दः तत्र दूराह्वाने उक्तः संबोधन पदं च वर्तते तस्मात् हेतोः आमन्त्रितस्य इति सूत्रं तत्र स्थलद्वये उपदिष्टम्। षष्ठाध्याये उपदिष्टं सः तत् सूत्रम् आमन्त्रितस्य च इति किं करोति तत्र आद्युदात्तं विदधाति। अष्टमिकं यद् आमन्त्रितं वर्तते सः अनुदात्तं विदधाति। एवं तस्य तयोः स्वरूपं भिन्नं भिन्नं वर्तते। एवं इन्द्र आगच्छति तत्र आघटकः आकारोऽपि उदात्तः वर्तते। कथम् उदात्तः वर्तते तत्र निपातः आद्युदात्तः इति सूत्रेण उदात्तः भवति। गच्छित्यादकः अत्रापि गौघटकः आकारः तत्र उदात्तः वर्तते। छघटकः अकारः इत्यत्रापि तत्र अनुदात्तः भवति। उदात्तानुदात्तः स्वरितः भवति। स एव स्वरितः स्वरः प्रकृतसूत्रेण उदात्तः क्रियते। एवं आगच्छ इन्द्र आगच्छ इत्यत्र अनेके तत्र उदात्ताः भवन्ति। तस्य तो तदे इन्द्रम् आगच्छ इति चत्वारः उदात्ताः। कथं चत्वारः उदात्ताः तत्र द्रघटकः इकारः उदात्तः, आघटकः आकारः उदात्तः, गौघटकः उकारः उदात्तः, छघटकः उकारः उदात्तः। इन्द्रघटकः इकारः, इन्द्रघटकः अकारः, द्रघटकः आकारः तत्र दूरात् संबोधने तस्य पाठः सत्त्वात् स उदात्तः भवति। आ इति आघटकः यः आकारः स निपाताद्युदात्तः इति सूत्रेण उदात्तः भवति। गम धातु अत्र धातुः सूत्रेण तत्र उदात्तः भवति। छघटकः अकारः यः वर्तते स यद्यपि अनुदात्तः, यतोहि अनुदात्तौ सिप्पितौ इति तात्पर्येण अत्र सिप् प्रत्ययः शप् प्रत्ययः वर्तते। सिप् प्रत्ययः तस्य तु हि स्थाने कृत्वा लोपः अत्र शप् प्रत्ययः। शप् प्रत्ययस्य पित्वात् अनुदात्तः किन्तु सः उदात्ताद् अनुदात्तः स्वरितः इत्यनेन स्वरितः भवति। स एव स्वरितः स्वरः। अनेन न सुब्रह्मण्यां स्वरितस्य तु उदात्तः इति सूत्रेण उदात्तः भवति। एवं चत्वारः स्वराः भवन्ति। पश्चिमः एकः अनुदात्तः। एवं अत्र विचारः भूयान् वर्तते किन्तु अस्माकं तत्र ध्येयं वर्तते महाभाष्यवचनं। तत्र पश्यामः भाष्यकारः किं विचारयति। भाष्यकारः कथयति सुब्रह्मण्यायाम् ओकारः उदात्तः भवति। उदात्तः यतोहि सः अनुदात्तः भवति इति कृत्वा उदात्तः जायते। सुब्रह्मण्यो एव आकार आख्याते परादिश्च इति एकं वार्तिकम्। कः विचारः अत्र वर्तते आकारः आख्याते परादिश्च उदात्तो भवति। यथा इन्द्र आगच्छ हरिव आगच्छ। तो आख्याते, आख्याते अर्थ आख्यातं नाम तिगन्तम्। तो आख्याते तिगन्ते यः आकारः सः परादिश्च। परादिश् नाम परस्य आदिः परादिः। यतोहि आकारात् परः गच्छ इति वर्तते। तो परादिः किं भवति उदात्तः भवति। अतः गच्छ इत्यत्र उदात्तः भवति इत्यत्र तात्पर्यम्। एवं तिङ् तिङः इति सूत्रेण अत्र वस्तुतः इन् आ इत्यस्मात् परस्तात् गच्छ इति सर्वम् अनुदात्तं भवितुम् अर्हति। अत्र यद्यपि अत्र निघातस्य प्राप्तिः भवति किन्तु तस्य निघातस्य निषेधः अनेन क्रियते। अत्र पूर्वत् अत्र स्वरिते कृत्वा अनेन उदात्त विधानं जायते इत्येव तात्पर्यम्। अग्रे तत्र वार्तिककारः वक्ति
वाक्यादौ च द्वे द्वे, अर्थात वाक्यादौ द्वे द्वे उदात्ते भवतः। यदा इंद्र आगच्छ हरिव आगच्छ, अत्र वाक्यद्वयम् इत्यस्य किं तात्पर्यम्? अर्थात वाक्यद्वयम् एकस्य वाक्यस्य अव्यवहितोत्तरं कथनं स्यात्। इंद्र आगच्छ हरिव आगच्छ, तो अत्र वाक्यादौ द्वे द्वे उदात्ते भवतः। अत्र द्वे द्वे उदात्ते भवतः। कथम्? अनन्तरोक्त प्रक्रिया इति भावः। अत्र इंद्र आगच्छ इत्यत्र इंद्र शब्दः तत्र उक्तः वर्तते, तत्र अन्तोदात्तः वर्तते। आगच्छ इत्यत्र आकारः उदात्तः वर्तते, किन्तु तिङतिङायि सूत्रेण सर्वानुदात्तः जायते। अनन्तरम् आकार घटकः आकारः उदात्तः भवति, स्वरितः भवति। अनुदात्तत्वाय उदात्तानुदात्तस्वरितः, अनेन सूत्रेण सह उदात्तः भवति इति कृत्वा अत्र द्वे उदात्ते। एवं हरिव आगच्छ इत्यत्रापि हरिवित्र वकार घटकः आकारः उदात्तः भवति, तिङतिङायि सूत्रेण आगच्छ इति अनुदात्तः जायते। अनन्तरं तत्र आकारः तत्र उदात्तानुदात्तस्य स्वरितः भवति, स च स्वरितः स्वरः अनेन प्रकृतसूत्रेण तत्र उदात्तः क्रियते। एवम् अत्र इंद्र आगच्छ हरिव आगच्छ इत्यत्र वाक्यादौ द्वे द्वे उदात्ते भवतः इति इत्यस्य तात्पर्यम्। अग्रे तत्र वार्तिकं वर्त भवति मघवन वर्जन, अर्थात मघवन शब्दः यत्र भवति तत् न जायते। यतो हि मघवन शब्दः अत्र आष्टमिकस्य आमन्त्रितस्य च इति सूत्रेण तत्र सर्वानुदात्त विधानं भवति। फलतः आगच्छ मघवन इत्यत्र मघवनित् सर्वानुदात्तत्वात् एतस् सूत्रस्य प्रवृत्तिर्न जायते। एवं वार्तिकमग्रे भवति सुत्यापराणामन्तः। किं तात्पर्यम् एतस्य? सुत्याः अर्थात सुत्या इति शब्दः परः यस्मात् एवं भूतः शब्दः। यदा तत्र प्रयोगे द्वहे सुत्यां त्रहे सुत्याम् इति वाक्यं भवति। अत्र सुत्या इति शब्दः परः यस्मात् एवं भूतः शब्दः कः भवति? द्वहे त्रहे। तो द्वये त्रये इति अनयोः प्रयोगयोः यः अन्तः हे घटकः एकारः स उदात्तः भवति तात्पर्यम्। एवम् असावित्यन्तः इति वार्तिकम्। अत्र असौ इति प्रथमान्तस्य बोधकम्, अर्थात् तत्र प्रयोगे यत् प्रथमान्तं पदं तस्य अन्तः उदात्तः भवति। यदा गार्ग्यो यजते वात्स्यो यजते, अत्र गर्ग शब्दात् वत्स शब्दात् तत्र यय प्रत्यय, तेन गार्ग्यः इति शब्दः सिद्ध्यति, वात्स्य इति शब्दः सिद्ध्यति। अत्र गार्घटकः याकारः वात्स्य घटकः याकारः सः उदात्तः वर्तते। तत्र वस्तुतः अत्र गार्ग्यः वात्स्य इत्यादि नित्यम् इति सूत्रेण आद्युदात्तः भवति गार्ग्यः वात्स्यः शब्दः। इति प्रत्ययान्ते अर्थात् यय प्रत्ययः अत्र सञ्जातः वर्तते। किन्तु सुत्याम् इति नहीं अत्र किन्तु अत्र गार्ग्यो यजते वात्स्यो यजते इत्यत्र प्रथमान्तं पदं भवति गार्ग्यः इति वात्स्यः इति वाक्ये। अतः अनेन तत्र वार्तिकेन सह अन्तोदात्तः भवति गार्गशब्दः वात्स्यशब्दः। एवम् अमुष्येत्यन्तः, अमुष्य इति षष्ठ्यन्तस्य उपलक्षणम्, अर्थात् वाक्ये यत् षष्ठ्यन्तं पदं तत् सह तस्य अन्तः उदात्तः भवति। यदा दाक्षेः पिता यजते, अत्र दाक्षे इति षष्ठ्यन्तं पदं तस्य अन्तः अत्र क्षे घटकः एकारः स उदात्तः भवति। एवं स्वान्तस्योपोत्तमं च अर्थात् स्यान्तस्य तत्र षष्ठ्यन्त शब्दः भवति, किन्तु तस्य अन्त्यस्य इति शब्दस्य अर्थात यह अकारांत षष्ठ्यंत शब्दः पुल्लिंगः
सः अत्र गृह्यते। यदा प्रयोगः भवति गार्ग्यस्य पिता यजते वात्स्यस्य पिता यजते, अत्र गार्ग्य शब्दः वात्स्य शब्दः, यद्यपि आद्युदात्तः वर्तते, तेन गा घटकः आकारः गार्ग्यस्य इत्यत्र, वा घटकः आकारः वात्स्यस्य इत्यत्र तत्र भवति। तो गार्ग्यस्य पिता यजते, वात्स्यस्य पिता यजते, एतस्मिन् वाक्ये स्यन्तं षष्ठ्यन्तं पदं भवति गार्ग्यस्य वात्स्यस्य, तस्य उपोत्तमम् उदात्तं भवति। उपोत्तमं नाम किम्? तो उपोत्तमम् उत्तमस्य समीपम् उपोत्तमम्। अत्र उत्तम शब्दः अन्त्यस्य वाचकः भवति। अत्र अन्त्यः भवति यकार घटकः आकारः गार्ग्यस्य इति, तस्य उपोत्तमं किं भवति? गार्ग्य इत्यत्र य घटकः आकारः, यतो हि सः अत्र गृह्यते उपोत्तम पदे, तो सः अत्र उदात्तः भवति यकार घटकाकारः उपोत्तम नहीं, तत्र गार्ग्यस्य इत्यत्र प्रथम यकार घटकः आकारः भवति। एवमेव वार्तिकं भवति वा नामधेयस्, अर्थात् वा नामधेयस्य स्यान्तस्य उपोत्तमम् उदात्तं भवति। अर्थात् नामवाची यः स्यन्तं षष्ठ्यन्तं पदं वर्तते तस्य उपोत्तमम् उदात्तं भवति। उत्तमं नाम अन्त्यं, तो अन्त्यस्य समीपम् उपोत्तमम्, उत्तमस्य तत् उत्तमस्य समीपम् उपोत्तमम्। अत्र देवदत्तस्य पिता यजते, अत्र नामधेयवाची स्यन्त शब्दः भवति देवदत्तस्य इति, तस्य अन्तः उदात्तः भवति। देवदत्तस्य पिता यजते, देवदत्तस्य पिता यजते, एवं रूपेण एतस्य विचारः सम्पद्यते। अग्रे सूत्रं भवति देवब्रह्मणोरनुदात्तः। अत्र भाष्यकारः कथयति, पूर्वं भाष्यकारात् भाष्यविवेचनात् पूर्वं तत्र काशिकायां सिद्धान्तकौमुद्याम् एतस्य सूत्रस्य किं तात्पर्यम्, एतस्मिन् विषये देवब्रह्मणोरनुदात्तः इत्यत्र काशिकाकारः अर्थं प्रतिपादयति सूत्रस्य। सुब्रह्मण्यायाम् एव देवा ब्राह्मण इति पठ्यते, तत्र पूर्वेण स्वरितस्य उदात्ते प्राप्ते अनेन अनुदात्तः क्रियते। पूर्वसूत्रेण तो स्वरितस्य प्राप्तिर्भवति, किन्तु अनेन अनुदात्तः क्रियते। अनेन अर्थात् देवब्रह्मणोरनुदात्तः इति सूत्रेण अनुदात्तः क्रियते। तदा देवब्राह्मणो स्वरितस्य अनुदात्तः, अनुदात्त आदेशो भवति, अर्थात् स्वरितस्य अनुदात्त आदेशः भवति। एवं एतस्य विषये कथयति। अत्र भाष्यकारः कथयति देव ब्रह्मणो अनुदात्तत्वम् एके इच्छन्ति, देवाः ब्राह्मणाः देवाः ब्राह्मणाः देव ब्रह्मणो अनुदात्तः। अत्र कश्चन विचारः कैयटेन नागेश भट्टेन च कृतं वर्तते। कृतः देवाः ब्राह्मण इत्यपदयोः वैयधिकरण्यम्, यदा पक्षद्वयं देवाः ब्राह्मण इत्यत्र सामान्याधिकरणम् एकः पक्षः, देवाः ब्राह्मणाः तत्र सामान्याधिकरणं नास्ति इति द्वितीयः पक्षः। तत्र प्रथमे पक्षे अर्थात् देवब्रह्मणोरनुदात्तत्वं केचन मन्यन्ते, तथा देवाः ब्राह्मणाः इत्यत्र अनुदात्तत्वं। तदा अत्र यदा वैयधिकरण्यं, यद्यपि अत्र देवाः ब्राह्मणाः देव इति प्रथमान्तं पदं बहुवचनान्तं तत्र ब्रह्माणः इत्यपि शब्दः बहुवचनान्तं प्रथमान्तं, तर्हि एक विभक्तित्वात् उभयोः सामानाधिकरणं दृश्यते। किन्तु एवं नास्ति। देवाः इति शब्दः
क्वचित् अन्यत्र पठितः, यत्र पठितः तस्य वाक्यस्य अंगं वर्तते। एवं ब्रह्माणः इति शब्दोऽपि कस्मिन् अन्ये वाक्ये पठितः, तस्य तत्र आश्रयः भिन्नः वर्तते। अतएव अत्र वैयधिकरण्यम्। तदेव ब्रह्माण इति पदयोर्वैयधिकरण्यम्। तदा पूर्वस्य आमन्त्रितस्य अविद्यमानत्वात्, अर्थात् यत्र देवाः अपि संबोधनान्तं पदं, ब्रह्माण इत्यपि संबोधनान्तं पदं, तत्र अष्टमिक षष्ठस्य आमन्त्रितस्य इति सूत्रस्य अत्र द्वयोः अपि पदयोः आमन्त्रितत्वादिदात्तत्वे शेषे निघाचे कृते सति अनेन सूत्रेण अत्र स्वरितत्वं विधीयते इति अनेन अत्र अनुदात्तः क्रियते। यदा तु देवब्राह्मण अनयोः सामानाधिकरणं भवति तदा किं जायते? तदा विभाषितं विशेषवचने बहुवचनम् इति विद्यमानत्वात् आमन्त्रितस्य इति निघातस्य सिद्धत्वात् अत्र तस्मिन् विषये देवब्राह्मणो और अनुदात्तः इति सूत्रस्य आवश्यकता न भवति। एवं अत्र विचारः अत्र सञ्जातः। यद्यपि एतस्मिन् विषये कैयटनागेशयोः कश्चन मतभेदोऽपि दृश्यते, तस्मिन् विषये वयं श्वः सम्यक्तया कथिताः स्मः। अधुना अत्रैव विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं, जयतु भारतम्।